सूक्ष्म सुघोष सुपद सुपद अनिर्मेण सदा आत्मयोनि स्वयं जातो वैखानः सामगायति कृतेन अनेन प्रथमावर्तनेन श्री स्वामिनः प्रथमावरप्रीयतां नमः अथ द्वितीयावर्तने विनियोगः ॐ विश्वस्मै नमः ॐ परमात्मा च मुक्तानां परमात्मे मेधामा कृतकर्मा प्रकारणः प्राणदः प्राणो धियः संवत्सरो व्यालः प्रत्ययः सर्वः निदाङ्गो वेदविद्कविः लोकामकृत्कामः कामप्रदप्रभुः युगानि कृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रविदनन्दजित विष्णो विशिष्टश्रेष्ठ श्रीखण्डी नहुषो वृषः क्रोधहरः अच्युतः प्रथितः प्राणदो वासवानुजः अपादाक्षः सहस्रपाद आवर्तनो निवृत्तात्मा संवृतमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः ज्ञानमुत्तमं सुकृतस्मृद्धर्मि सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवपृथुः हिरण्यगर्भस्था सात्विकः सत्यः सत्यधीर्घः सङ्ग्रहः सर्वो जगात्मा नियमो नमः महाक्षो गरुडध्वजः ज्ञानमुत्तमं